देवा नमस्ते नो पटजं ददेजं विष्णो दच्चनो दीर्घजं भोजं मे ददामि कृपां ददामहे सुगन्धिं प्रतिवर्धनं पूर्वारुणवन्दनं दोमुखीतनामदाते दर्पातमे पंजाबीजमे दुर्लक्षमे दुर्यवाचमे दुर्यवाचमे दुर्योहीजमे वाचमे भट्टोहीजमे वाचमे यज्ञेन कल्पतां नो यज्ञेन कल्पतां शिवानो यज्ञेन कल्पतां नो यज्ञेन कल्पतां चक्षो यज्ञेन कल्पतां चोत्रं यज्ञेन कल्पतां नो यज्ञेन कल्पतां यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पतां ओम शान्तिः सुतादेवी समेत भगवत्तवरुद्राय नमः जपं समर्पयामि फलविकर्णाय नमः गन्धान् धारयामि फलविकर्णाय नमः पुष्पाणि समर्पयामि फलाय नमः धूपमाग्रापयामि बलप्रमदनाय नमः दीपं समर्पयामि सर्वभूतनमनाय नमः कदलीफलं निवेदयामि मनोन्मनाय नमः ताम्बूलं समर्पयामि तद्गुरुयाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् वीराञ्जनं समर्पयामि भवं भवाब्दं देवं पुत्रपौत्रबलप्रदं धर्मार्थकाम्यमोक्षाणां भजे दातारमीश्वरम् ओम भगवत्पवनमस्तुभ्यं सुता जलसहितासितानग सत्यागं पदात्यागं सदा मङ्गलभावनं सुतादेवी समेत भगवत्पवरुद्राय नमः इदमर्घ्यं सुतादेवी समेत भगवत्पवरुद्राय नमः इदमर्घ्यं सुतादेवी समेत भगवत्पवरुद्राय नमः इदमर्घ्यम् अनेन कसमवाद श्रीरुद्रदेवेन सुतादेवी समेत भगवान् भगवत्पवरुद्राय सुप्रीतो सुप्रसन्नो वरदो भूत्वा अस्सदितमानस्य सर्वेषां महाजनानां विगते वसतां विपदां चतुष्पदां च प्रणीतां निरोगत्वा सिद्धिप्रदपूजादिति भवन्तो महान्तो न गृह्णन्तु एकादशमानरुद्रजपं मागतेत् ओम नमो भगवते रुद्राय ते रुद्रमन्यवरुदोदयवे नमः जातयितुश्रीपतमाशुभं बभूवते तनुः शिवागभ्याजातपदजानो खटितम् आनस्तनुवादन्तनुजागिरिगन्धाविजागरेः नाम्यशङ्गिरिगन्धकर्ते गर्यन्तवे शिवाङ्गिरिददाङ्कुरमामिकं देवपुरुषं जगते शिवे नमददाद्वागिरिदाब्जावदामदे जगदिजुष्मकं सुमनादते अद्यवो तदधिवक्ता प्रथमो देभ्यो विजगे अगेकं ददर्वाहान्यं कन्यकुर्दति ताम्रोर्णउदवभ्यक्षमङ्गलः ये जयमागं रुद्राभितो दिक्षुत्सुदानकर्षजोपैरागं तयेमहे असभ्यो वदर्भतिनीलग्रीवो विलोकितः आदिगन्नदे जन्नुदगाद्यः अभवज्जलमुद्रकं जगद्राजतदेशे श्रीजगन्यानाम्बादिकोणसुमनाभव विद्यन्तनप्रवर्तिनो विदज्जवानभागं मुद अनेतन्नचेदवा पुरञ्जनिदङ्गतिः जातेः स्वर्णे दृष्टमगस्ते बभूवते तनुः तयास्मान्युष्टदक्षमजग्मजापरिभुज नमस्ते अस्वादिवाजानाथजालिविष्णवेः स्वाभ्यां तदे नमो ताभ्यां तपदन्दने हरिदेरन्दनो हि जरस्मान् प्रणक्तविष्टदः अतो जयति दृष्टवारेऽस्मिन् निवेगितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय दयाय त्रिपुरान् वराय त्रिकालाग्निकालाय कालाग्नि रुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यपादवे नान्ये विधाञ्च
सर्वेभ्यः पदूनां पदये नमो नमः तद्विञ्जराय श्रीमदेवदीनां पदये नमो नमः राजिनिव्याधीर्नानां पदये नमो नमः गणिकेराजोगवीदिने पदये नमो नमो भवत्सकेत्यै जगदां पदये नमो नमो रुद्राय पदाविने क्षेत्राणां पदये जगमानाय व्याधिनीनां पदये नमो नमः नेत्रेणानां पदये नमो नमः नां पदये नमो नमः वज्रदेवतिमञ्जले साजूनां पदये नमो नमः देवविजराजान्यानां पदये नमो नमः ज्योतिवानं दब्जावृष्णदां पदये नमो नमः जरभ्यप्रगन्धानां पदये नमो नमः उद्दीजिने गिरिजराजकुटुम्बानां पदये नमो नमः ज्योदन्वादिभ्यश्च वो नमो नमः दन्वानेभ्यः प्रतिददानेभ्यश्च वो नमो नमः स्तुत्यो विद्यभ्यश्च वो नमो नमः हीनेभ्यश्च दानेभ्यश्च वो नमो नमः जाग्रभ्यश्च वो नमो नमः तिष्ठभ्यो दावभ्यश्च वो नमो नमः सभाभ्यश्च भावतिभ्यश्च वो नमो नमः श्रेभ्यो इभ्यश्च वो नमः नमः व्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नमः गणाभ्यश्च गङ्गदेभ्यश्च वो नमो नमः तेभ्यो वृक्षपतिभ्यश्च वो नमो नमः व्रातेभ्यो व्रातपतिभ्यश्च वो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमः विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः मकरचारुण्डकेभ्यश्च वो नमो नमः ऋतुभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमः